मनोये मां निश्चयुक्त उपासते श्रद्धया पर्योपेत ते मे युक्त तमामताः यद्वत्सरम् अनित्येशम् अव्यक्तं पर्युपासते सर्वत्र गमचिञ्चं च कूटस्थम् अचलं ध्रुवं सन्नियम् इन्द्रियग्रामं सर्वत्र समबुद्धयः ते ब्रह्मवन्ति मावेम सर्वमूढा इति रताः क्लेशोऽधि कतरस्तेषाम् अव्यक्ता सत्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धृत्य मृत्युः संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशिता चेतसा मय्येव मनादस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतवोढुं न संशयः अदचित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातं धनञ्जय अभ्यासे समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वं सिद्धिमवाप्स्यसि अरैतदप्यसिद्धोऽसि कच्छुं मज्जोगमाश्रितः सर्वकर्म फलत्यागी यथात्मवान् सेहो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं निशिष्यते ज्ञानात् कर्मफलत्यागी ततः कुरु यथात्मवान् सेहो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं निशिष्यते ज्ञानात् कर्मफलत्यागी यागाचान्ते अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःख सुखक्षमे सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पिता मनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विज